ॐ मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे ऊनपञ्चाशः पाठः अथवा नवचत्वारिंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् नवचत्वारिंशे पाठे तत्र वयं पद्दन्नो मासर्नषसन्यूषन् दोषन्यकिञ्चकन्नुदन्नासञ्छस्प्रभृतिषु इति सूत्रगतं विचारं कृतवन्तः। तत्रापि विशिष्य आकडारादेका संज्ञा इति सूत्रस्थः विचारः अस्माभिः तत्र कृतः। यद्यपि विगतपाठे एव आकडारादेका संज्ञा इति सूत्रस्थः विचारः अस्माभिः आरब्धः, परन्तु तत्र व्याख्यागताः विशिष्टाः विचाराः अस्माभिः कृताः। तत्र या संज्ञा अष्टाध्यायीक्रमे परत्वं भजते सा यस्याश्च संज्ञायाः निरवकाशत्वं भवति, अन्यत्र अवकाशः न भवति, सा संज्ञा तत्र प्रवृत्तिम् अर्हति। द्वयोः संज्ञयोः अथवा ततोपि अधिकासु संज्ञासु क्वचित् एकत्र प्राप्तासु इति। अतः तस्मात् शसादौ अचि भसंज्ञा एव भवति, पदसंज्ञा तु न भवति इति उक्तम्। अतः कृत्वा दन्तशब्दस्य स्थाने दत् इति यः आदेशः अस्माभिः कृतः तस्य आदेशस्य यः तकारः सः तकारः पदान्तत्वात् जष्टुं न प्राप्नोति। कुतः? यतः तस्य पदसंज्ञा एव नास्ति, भसंज्ञायां तस्य बाधः क्रियते। अतः ततः परं तत्र दतः इति रूपं साधितं, तृतीयाविभक्तेः एकवचने दता इति साधितम्। अन्यानि चापि अत्र सर्वाणि रूपाणि अस्माभिः साधितानि। तदनन्तरं मास इति अकारान्तशब्दविषये अस्माभिः चिन्तनम् आरब्धम्। मास इति अकारान्तस्य शब्दस्य स्थाने मास् इति सकारान्तः आदेशः भवति। अतः तत्र द्वितीया बहुवचने मासः, मासान्, ततः अग्रे तृतीयातः आरभ्य मासान्, मासेन, मासाभ्यां, माभ्यां, मासाभ्यां, माभिः इत्यादीनि रूपाणि अस्माभिः सप्तम्यन्तानि दृष्टानि। सप्तमी बहुवचने तत्र मास्सु, मास्सु इति रूपं च दृष्टं। तत्रापि नाम गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्, माभ्यः इत्यादिः आदिशब्दार्थः। माससु इति स्थिते ऋत्वे खर्वसानयोः इति विसर्गे वाशरी इति सत्त्वविकल्पः। मास्सु, मास्सु एवञ्च विसर्गस्य विकल्पेन सत्त्वं भवति, रूपद्वयं तत्र लभ्यते। ततः पक्षे, यस्मिन् पक्षे मास् इति आदेशः न भवति तत्र मासेषु इति रूपं भवति। अतः रूपत्रयं सप्तमी विभक्तेः बहुवचने तत्र अस्माभिः दृष्टम्। ततः परम् इदानीम् गतपाठे तु एतावानेव विशेषः आसीत्। अयं च ऊनपञ्चाशः पाठः प्रवृत्तः इति वयं जानीमः। अधुना तावत् प्रकरणस्यास्य पञ्चाशः पाठः तत्र भवति आरब्धः। अस्मिन्
पञ्चाशे पाठे अस्माभिः अग्रिमं सूत्रम् अधुना पठनीयं वर्तते। तत्र अग्रिमं सूत्रं वर्तते। आम्, विशेषश्च यूषशब्दसन्दर्भे आरब्धः वर्तते इत्यपि वयं जानीमः। यूष इत्यस्य शब्दस्य स्थाने यूषन् इति आदेशः भवति पद्दन्नोमासन्नषदन् यूषन् इत्यादिना सूत्रेण। अतः तत्र यानि रूपाणि भवन्ति तानि रूपाणि इदानीम् अस्माभिः साधनीयानि वर्तन्ते। तद्व्याजेन च अन्याः अपि शास्त्रगताः व्यवस्थाः अत्र अस्माभिः वर्तन्ते, ज्ञेयाः। समीचीनं। तर्हि यूषशब्दः वर्तते, तस्य तु पश्चात् अर्थादिकमपि सर्वं कथयिष्यति व्याख्याता, परन्तु ततः पूर्वं तत्र कस्यचित् अधिकारस्य अपेक्षा वर्तते। तदधिकारे वर्तमानस्य सूत्रविशेषस्यापि अपेक्षा वर्तते। अतः विनूतनं तत्र अधिकारविशेषं ज्ञापयन् अस्ति अस्माकं कृते ग्रन्थकारः। स च भवति एवं भस्य इति इत्यस्ति अधिकारसूत्रम्। तत्र षष्ठीविभक्तेः एकवचनं भवति, वयं जानीमः। मूलशब्दस्तु तावत् भ इत्येव तत्र भवति। अतः अधिकारः अयं क्व वर्तते इति चेत् षष्ठाध्यायस्य चतुर्थपादस्य 39अधिकशततमं सूत्रं भवति। अस्य विषये कदाचित् व्याख्यासु पूर्वं चर्चा कृता वर्तते, साक्षात् तु अधुना पठ्यमानं वर्तते। अत्र प्रक्रियायाः अपेक्षानुरोधेन षष्ठाध्यायस्मरणम् अत्र वर्तते, अथवा षष्ठाध्यायसूत्रस्य स्मरणम् अत्र क्रियमाणं वर्तते इति। आम्, तर्हि तत्र कथयति इत्यधिकृत्य इति। एवं रीत्या इदम् अधिकारसूत्रम् अत्र उच्यते इति। पश्यन्तु, षष्ठाध्यायस्य चतुर्थः पादः खलु एषः। इतः आरभ्य पादसमाप्तिं यावत्, नाम चतुर्थाध्यायस्य षष्ठाध्यायस्य अस्य चतुर्थपादस्य समाप्तिः यत्र भवति तावत् पर्यन्तम् अयम् अधिकारः भवति इति भावः। समीचीनं। तदेव व्याख्याता कथयति इत्यधिकृतं स्पष्टमेव इति। अधिकृतं वर्तते, अधिकारः अयं वर्तते, अतः अयं विषयः स्पष्ट एव वर्तते। अत्र विशेषेण किमपि वक्तव्यमिति नास्ति। अग्रे कथयति यूषशब्दः मण्डवाची इति। नाम यस्य शब्दविषये अस्माभिः इदानीं पठ्यमानं वर्तते। पद्दन्नोमास् इत्यत्र मध्ये द्वित्राः शब्दाः त्यक्ताः, कुतः? लिङ्गान्तरत्वात्। नाम स्त्रीलिङ्गे ते शब्दाः वर्तन्ते, अथवा केचन अत्र नपुंसकलिङ्गे अपि वर्तन्ते। ते च शब्दाः तत्तत्प्रकरणे व्याख्यास्यन्ते लिङ्गानुरोधेन, लिङ्गक्रमानुरोधेन। तर्हि कथयति यूषशब्दः मण्डवाची। अग्रे कथयति मुद्गामलकयूषस्तु भेदी दीपनपाचकः इति वैद्यशास्त्रे प्रसिद्धम्। नाम एवं रीत्या वैद्यशास्त्रे यूषशब्दस्य एतानि अपि तत्र, नाम इति वैद्यशास्त्रे तत्र यूषविषये उच्यते। तर्हि यूष इति मण्ड इति उक्तं खलु। मण्ड इति नाम कोऽर्थः तद्द्रष्टव्यमस्ति। मण्डः, मण्डम् इति नपुंसकलिङ्गे वर्तते, मण्डः इत्यपि वर्तते। शाकभेदः इत्युच्यते। एरण्डवृक्षः इत्यपि उच्यते। पुल्लिङ्गे एते अर्थाः वर्तन्ते। नपुंसकलिङ्गे तावत्
नपुंसकलिङ्गे तु तत्र सर्वेषाम् अन्नदध्यादीनाम् अग्ररसः एवमपि उच्यते। परन्तु शाकविशेषः अथवा तदेव एरण्डवृक्षः इत्यपि उच्यमानं वर्तते। नाम लघुवृक्षक इव भवति, क्षुप इव भवति तत्। इतोपि विशेषाय तु तत्र द्रष्टव्यं, कोशान्तराणि अपि द्रष्टव्यानि। मया तु शब्दकल्पद्रुमे सद्यः दृष्टं। व्याख्याता तु तत्र नाम अयं शाकविशेषः अथवा औषधविशेषः वर्तते इति कृत्वा वैद्यशास्त्रस्य अपि तत्र पङ्क्तिं दत्तवान्, लिखितवान् अस्ति। मुद्गामलकयूषस्तु भेदीदीपनपाचकः इति कथितवान्। इति वैद्यशास्त्रे प्रसिद्धं वर्तते। अस्तु, कथयति तस्य पद्दन् इति यूषन्नादेशे, यूषन् अस् इति स्थिते शसि परतः खलु अयमादेशः। परन्तु तर्हि प्रथमाविभक्तौ कानि रूपाणि अत्र? यूषः, यूषौ, यूषां, रामवत्। द्वितीयाविभक्तेः एकवचने द्विवचने चापि रामशब्दवतेव अत्र रूपे भवतः। तदपि भवन्तः जानन्ति, यूषं यूषौ इत्येवम्। तदनन्तरं तत्र तृतीयाविभक्तेः एकवचनप्रसङ्गे यूषन् अस् इति तत्र स्थितिः भवति। यद्यपि तत्रापि यदा यूषन् इति आदेशः न भवति तत्र रामवत् रूपाणि तु भवन्तः जानन्ति एव। तत्र यूषान् इति भविष्यति रामान् इति वत्। अस्माभिः इदानीं यूषन्नादेशपक्षे चर्चा तत्र कर्तव्या वर्तते। समीचीनं। तर्हि तत्र उच्यते आम्, यूषन् अस् इति स्थिते सूत्रमारभ्यते तत्र। नाम अत्र कार्यं द्वितीयविभक्तेः बहुवचने अत्र किं कार्यं कर्तव्यं, केन च सूत्रेण कर्तव्यं, तदर्थम् अत्र सूत्रम् आरभ्यमाणं वर्तते। तच्च एवम् अल्लोपो नः इति। तत्र सूत्रे त्रीणि पदानि वर्तन्ते। अत् इति एकं पदं वर्तते, तद्विषये व्याख्याता कथयन्नस्ति, पश्यन्तु। अत् इति लुप्तषष्ठीकं भिन्नं पदम्। नाम अत् इति वस्तुतः अतः इति वर्तते तत्, परन्तु तत्र षष्ठी लुप्ता वर्तते। अतः अत् इत्येव तत्र श्रूयते। तोर्लि इत्यनेन सूत्रे सन्धिवशात् तस्य तकारस्य लकारादेशः अस्ति श्रूयमाणः, तावदेव। एवं खलु? तर्हि कथयति लुप्तषष्ठीकं भिन्नं पदं। द्वितीयं पदं किं वर्तते? लोपः। तद् प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। तृतीयं पदं किं वर्तते? अनः। तद् अन् इत्यस्य षष्ठ्यन्तं वर्तते। अस्य पदस्य विषये कथयन्नस्ति व्याख्याता, पश्यन्तु। अन इति अवयवषष्ठ्यन्तम्। अन इति अवयवषष्ठ्यन्तम्, अवयवषष्ठी तत्र वर्तते, स्थानषष्ठी नास्ति। सम्यक्। आम्, अत् इत्यत्र या लुप्तषष्ठी, नाम षष्ठी इति षष्ठी अस्ति इति यदुक्तं, तस्याः लोपः जातः अस्ति इति यदुक्तं, तर्हि सा तु स्थानषष्ठी एव। नाम अकारस्य लोपादेशः इति भविष्यति। परन्तु अनः इत्यत्र तु स्थानषष्ठी नास्ति। अनः इत्यत्र तु तत्र अवयवषष्ठी एव भवति। अतः नाम अन् इत्यस्य इति अर्थः भवति। अन् इत्यस्य यः अकारः, अन् इत्यस्य यः अत् अर्थात् अकारः, ह्रस्वः अकारः इति अर्थः तत्र ज्ञातः भवति। एवं खलु? तर्हि अग्रे कथयति मूले व्याख्यायां पश्यन्तु। अन इति अवयवषष्ठ्यन्तम् अतः विशेषणं, नाम अत् इत्यस्य विशेषणं भवति। अतः एव अयम् अर्थः आगच्छति। अग्रे पश्यन्तु। अत् इति लुप्तषष्ठीकं भिन्नं पदं, क्षन्तव्य, अनः अवयवः यः अकारः तस्य लोपः इति। एवं खलु? अन् इत्यस्य अवयवभूतः यः अकारः तस्य लोपो भवति इति तत्र सूत्रार्थः उच्यते।
समीचीनम्। अग्रे कथयति। न समग्रतया सूत्रार्थः तु वक्तव्यः वर्तते, परन्तु सद्यः नाम अनः यः अकारः तस्य लोपः भवति इति एतावान् अर्थः सूत्रं दृष्ट्वा ज्ञायते। परन्तु अत्र इतोपि विवक्षितं वर्तते। इतोपि तत्र भस्य इति अधिकारः यः आगतः तस्यापि अत्र सम्मेलनं कर्तव्यं वर्तते। अपि च अङ्गाधिकारे एषः विषयः भवति, अतः अङ्गत्वविचारोऽपि अत्र स्वीकर्तव्यः वर्तते। अतः व्याख्याता अग्रे कथयति। अङ्गस्य इति अधिकृतम्, एवं खलु षष्ठाध्यायस्य चतुर्थपादस्य प्रथमं सूत्रं भवति अङ्गस्य इति। अङ्गस्य इति अधिकृतम् इह अवयवषष्ठ्यन्तम् आश्रीयते। नाम अङ्गस्य इति यः अधिकारः अत्र आगच्छति सः अवयवषष्ठीत्वं, नाम तत्रापि अवयवषष्ठी एव वर्तते व्याख्यानात्। अङ्गस्य इत्यत्रापि अवयवषष्ठी एव उच्यते इति भावः। समीचीनं। ततः तत्र कथयति तच्च अनः इत्यत्र अन्वेति, नाम अङ्गस्य यदि अवयवषष्ठ्यन्तं यद् अनुवर्तते तत् अनः इत्यत्र तस्य अन्वयः भवति। अस्मिन् सूत्रे यः अनः, यत् अनः इति पदं वर्तते अवयवषष्ठ्यन्तं तत्र अन्वेति, नाम तत्र तेन पदेन सह तस्य सम्बन्धः वर्तते इति भावः। सम्यक्। अग्रे कथयति। अङ्गावयवः यः तदवयवस्य अकारस्य लोपः इति। एतावता किं लब्धम्? अङ्गावयवः यः अङ्गं च किं भवति वयं जानीमः। यस्मात् प्रत्ययविधिस्तदादिप्रत्ययेकं तदवयवः यः एवं खलु। तदवयवस्य अकारस्य लोपः इति, नाम तदवयवभूतः यः अकारः तस्य लोपः भवति इति एतावता लब्धं वर्तते। पुनः अग्रे कथयति। भस्य इति अधिकृतं। भवन्तः अपि पश्यन्तः स्युः, नाम कथं तत्र केवलस्य मूलसूत्रे विद्यमानानां पदानां कः अर्थः अवगम्यते, कथञ्च तत्र अनुवृत्तिवशात् अधिकाराणाम् अनुवर्तनवशात् अथवा अधिकाराणां तत्र सम्प्राप्तिवशात् कथम् अर्थः तत्र अग्रे अग्रे वृद्धिं प्राप्नुवन् वर्तते इति। इदानीं पश्यन्तु, अग्रे पुनः वृद्धिं प्राप्स्यति। कथयति। भस्य इत्यधिकृतं, नाम भस्य इत्यस्य अधिकारः अत्र भवति। सम्यक्। अग्रे कथयति। अनः इत्यनेन अन्वेति। तदपि अनः इत्यनेन एव अन्वेति। अङ्गस्य इत्यपि अनः इत्यनेन एव अन्वेति। सम्यक्। ततश्च अग्रे कथयति। ततश्च अनः असर्वनामस्थानयजादिस्वादिपरत्वं लभ्यते। अयमर्थः कुतः लभ्यते? यतः भसंज्ञा कदा भवति? अस्माभिः अचिरेण एव पठितं पूर्वं। यचिभं कप्रत्ययावधिषु तत्र ये प्रत्ययाः उक्ताः वर्तन्ते स्वादयः, तेषु अजादयः ये प्रत्ययाः भवन्ति अथवा यकारादयः ये प्रत्ययाः भवन्ति तेषु परतः पूर्वं विद्यमानस्य भसंज्ञा भवति। एवं खलु। तस्य च अधिकारः अत्र उक्तः वर्तते। यद्यपि भसंज्ञा प्रथमे पादे उक्ता, परन्तु भसंज्ञायाः अधिकारः अत्र वर्तते, नाम अत्रापि भसंज्ञामाश्रित्य कार्याणि भवन्ति इति। एवं खलु। तर्हि कथयति। ततश्च अनः असर्वनामस्थानयजादिपरत्वं लभ्यते, नाम यचिभम् इति सूत्रकारणात् तस्य नाम भ संज्ञया सम्बन्धः वर्तते इति कृत्वा प्रकृते अपि तत्र सः अर्थः, नाम भ इति श्रवणेन तत्र पाणिनीयव्याकरण गतः यः अर्थः लभ्यते सः तस्यापि अर्थस्य अत्र उपस्थितिः भवति। सर्वनामस्थानयजादिपरत्वम् अत्र अनः लभ्यते इति। तदाह अङ्गावयव इत्यादिना एतावत् तत्र सर्वमपि विचार्य ततः सूत्रार्थः अस्ति उच्यमानः।
मूले पश्यन्तु। तर्हि मूले इदानीं सूत्रार्थः अवगन्तव्यः। अङ्गावयवः असर्वनामस्थानयजादिपरः यः अन्, नाम अत्र अन् अपेक्षितः। कीदृशः अन् अपेक्षितः? यः कस्यचित् अङ्गस्य अवयवभूतः भवति। समीचीनम्। अस्माकं सविधे यद् उदाहरणम् अस्माभिः स्वीकृतं वर्तते तदेव पश्यन्तु। यूषन् अस् अर्थात् शसः अस् तत्र उपलब्धः वर्तते, परतः वर्तते। यूषन् अस् अङ्गं किं वर्तते? यूषन् वर्तते। कुतः वर्तते? यतः तस्मात् प्रत्ययः विहितः वर्तते। एवं खलु? तस्य अवयवभूतः अस्ति खलु, तस्य एकदेशः अन् इति। एवं खलु? अपि च सः भसंज्ञकोऽपि वर्तते। कुतः? असर्वनामस्थानयजादिस्वादिपरः वर्तते। यतः तस्मात् परतः तादृशः प्रत्ययः वर्तते शस् इति, यस्य अस् इति अवशिष्टं वर्तते, सः असर्वनामस्थानसंज्ञकोऽपि वर्तते। सः सर्वनामस्थानेषु स्थानसंज्ञकेषु पञ्चसु नान्तर्भवति। पुनः यजादिः अपि वर्तते, नाम यजादौ अपि अजादिः वर्तते, तस्य आदौ अच् वर्तते। एवं खलु? अतः तत्र इदमपि अत्र यूषन् इत्यत्र विद्यमानस्य अन् इत्यस्य कृते लब्धम्, अथवा सः तादृशः अस्ति। यः अन् कथयति, यः अन् सूत्रार्थं पश्यन्तु। यः अन् तादृशः एव यः अन् यः अस्माकं सविधे अत्र लब्धः वर्तते, तस्य अकारस्य लोपः स्यात्। तत्र यः अकारः वर्तते तस्य अकारस्य लोपः भवति इत्यर्थः। सम्यक्। तर्हि एतेन लोपः भविष्यति। का स्थितिः लप्स्यते? यू ष् न, यतः अन् इत्यस्य अकारस्तु गतः, अतः यूष् न यूष्ण इति लब्धं। तदनन्तरं वयम् अग्रे सूत्रं पठिष्यामः। तेन सूत्रेण णत्वं भविष्यति। यूष्ण अस्, यूष्णस् सस्यऋत्विसर्गति यूष्णः इति रूपम् अस्माभिः साधयिष्यते, अग्रे साधयिष्यते। एवं खलु? अतः प्रकृते तत्र एवं सूत्रार्थः यः अस्माभिः ज्ञातः, तस्य यूषन् अस् इत्यत्र एवं रीत्या नाम सङ्गतिः भवति, समन्वयनं भवति इति ज्ञातम्। एतच्च बुद्धौ स्थापनीयं। सद्यः रूपसिद्धिः ग्रन्थक्रमानुसारं न जाता वर्तते। अस्माभिः तु तत्र संक्षेपेण सरलतया अत्र कः विषयः प्रवर्तते, रूपे कथं प्रवृत्तिः अस्य सूत्रस्य इति सरलतया एतावता उक्तं वर्तते। मूलग्रन्थानुसारं वा व्याख्यातुः अनुसारं वा इतोपि यूष्णः इत्यस्य रूपस्य सिद्धिः न जाता वर्तते। समीचीनं। तर्हि इदानीं व्याख्यायां केचन विचाराः ये मूले नोक्ताः ते सन्ति उच्यमानाः। किं कथयति पश्यामः। कथयति अन्नन्तस्य भस्य अङ्गस्य लोपः स्यात् इति प्राचां व्याख्याने तु तक्षणा इत्यत्र तकारात् अकारस्यापि लोपप्रसङ्गः। नाम प्राचीनैः अस्य सूत्रस्य व्याख्यानम् एवं रीत्या कृतं वर्तते, परन्तु तेषाम् अनुगुणं यदि अत्र सूत्रस्य अस्य व्याख्यानं क्रियेत तर्हि तत्र नाम काचित् अनिष्टता लभ्येत। नाम इष्टं रूपम् एकं वर्तते, तत्र तक्षणा इति, तस्य सिद्धिः न स्यात्। किं कथयति पुनः पश्यन्तु। नाम ते कथं सूत्रार्थं कुर्वन्ति। अन्नन्तस्य भस्य अङ्गस्य
नाम तादृशं तत्र अङ्गं भसौन्यकं यत् अन्नन्तं भवति, तस्य अकारस्य लोपः स्यात्। कः भेदः अस्ति? यद् मूले ग्रन्थकारेण सूत्रार्थः कृतः, अनेन च यः सूत्रार्थः क्रियमाणः वर्तते, तयोः सूत्रार्थयोः भेदः कः अस्ति? तत् अत्र जागरूकतया पश्यन्तु। मूले उच्यते यत् अङ्गावयवः असर्वनामस्थान यजादिस्वादिपरः यः अन् तस्य अकारस्य, परन्तु एते किं वदन्तः सन्ति प्राचीनाः? अन्नन्तस्य भस्य अकारस्य। एते अन् इत्यस्य अकारस्य इति न कथयन्तः सन्ति, परन्तु अन्नन्तं यदङ्गं तस्य अकारस्य। तर्हि एतेन कः अर्थः आयाति? एतेन अर्थः एषः लभ्यते यत् अन्नन्तं यद् वर्तते तस्य यः कोऽपि अकारः भवतु, सः अन् इत्यस्य अकारः वा भवतु अथवा तस्मिन् शब्दे विद्यमानः तद्भिन्नः कश्चन अन्यः अकारः भवतु, तस्य लोपः भवति इति अर्थः अत्र लप्स्यते। एवं खलु? तथा यदि अर्थं कुर्मः तदा तक्षण इत्यत्र तकारात् अकारस्यापि लोपप्रसङ्गः इति उच्यते। तक्षन् इति शब्दः वर्तते, समीचीनं। तत्र तक्षन् इत्यत्र षकारोत्तरवर्ती यः अकारः वर्तते तस्य तु लोपः। एवं खलु? तस्य तु लोपः भवत्येव, परन्तु अन्नन्तम् अङ्गं किं वर्तते? तक्षन् इति समग्रमपि अङ्गं वर्तते खलु? तत्र अन् इत्यस्य एव अकारः अस्ति इति तु नास्ति खलु? तक्षन् इत्यत्र यः तकारात् परतः विद्यमानः वर्तते अकारः, तस्यापि लोपः भविष्यति। कुतः? यतः इदम् अन्नन्तम् अङ्गं वर्तते। तर्हि क्षन् तक्षण तकारात् परतः विद्यमानः अकारः एव न तिष्ठेत्, अनिष्टं रूपं स्यात्। अतः प्राचीनैः यद् व्याख्यानं कृतं वर्तते तत्र किञ्चित् परिष्करणीयं, नाम सूत्रस्य अर्थः यः कृतः सः किञ्चित् परिष्करणीयः इत्युच्यते। तदेव काशिकां यदि वयं पश्यामः तत्र उच्यते अनित्येवम् अन्तस्य भस्य अकारस्य लोपः भवति इति तत्र उक्तं वर्तते। तद् वस्तुतः चिन्तनीयमेव वर्तते। अतः युज्यते अयं विचारः, नव्यानाम् अत्र युज्यते। एतत् तक्षन् इत्यपि अन्नन्तम् एव अन्नन्त एव खलु शब्दः वर्तते वा न वा? तर्हि तत्र विद्यमानस्य भसौन्यकस्य तत्रापि नाम अन् इत्यस्य अकारस्य लोपस्तु भविष्यति, परन्तु अन्यः अपि तत्र यः अकारः राजते तस्यापि लोपः भविष्यति इति भावः। समीचीनम्। आम्, परन्तु तक्षण इति रूपम् एतैः उच्यमानं वर्तते खलु? तक्षन् इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तम् इदं रूपं भवति। एवं खलु? परन्तु तत्र प्रत्ययः कः? सुप्रत्ययः। नैव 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 क्षन्तव्यः, सुप्रत्ययः नास्ति, टाप् प्रत्ययः वर्तते। प्रथमाविभक्तेः एकवचने तु तक्षा इति रूपं भवति, तृतीयाविभक्तेः एकवचनस्य प्रसङ्गः एषः, तक्षन् टा। तृतीयाविभक्तेः एकवचने टा इति प्रत्ययो भवति खलु? तक्षन् टा, तक्षन् आ, तक्ष तदेव भसौन्या भवति तक्षन् इत्यस्य। अतः लोपो नः इत्यनेन अन् इत्यस्य यः अकारः तस्य लोपः क्रियते। परन्तु प्राचीनैः यथा सूत्रार्थः उक्तः तथैव यदि सूत्रार्थः अस्माभिः स्वीक्रियेत तर्हि तु कष्टं खलु? कष्टं नाम इदमेव, तकारोत्तरवर्ती अकारः अपि लुप्तः भविष्यति। यदि तु कथयामः तत्र भस्य तत्र अङ्गावयवस्य यः अन्, तर्हि तस्य एव केवलस्य अनः अकारः लुप्यते इति यदि कथयामः तर्हि तु तक्षन् इत्यत्र अङ्गावयवः यः अन्
तस्य अकारस्य एव लोपः भविष्यति। तकारोत्तरवर्तिनः अकारस्य लोपः न भविष्यति, यतः सः अन् इत्यस्य अवयवः नास्ति। सः तु त इत्यस्य अवयवः वर्तते, अतः। समीचीनम्। अतः एवं रीत्या प्राचीनानां व्याख्यानं किञ्चित् अपूर्णं वर्तते इत्युक्तम्। एवम् अन्यथापि अस्य व्याख्यानं यदि क्रियते तदापि इष्टानि न लभ्यन्ते, इष्टरूपं न लभ्यते। तदपि अग्रे विचारयन् अस्ति ग्रन्थकारः। कथयति पश्यन्तु। भस्य अङ्गस्य अनः अकारस्य लोपः। किमुच्यते? भस्य अङ्गस्य अनः अकारस्य लोपः इति यदि उच्यते, इति व्याख्याने तु अनसा मनसा इत्यत्र अतिव्याप्तिः। पश्यन्तु तर्हि एवं रीत्या सूत्रार्थः यः कृतः, मूले च यः सूत्रार्थः कृतः, कः भेदः अस्ति? अत्र उच्यते भस्य अङ्गस्य अनः अकारस्य लोपः। मूले किमुक्तम्? अङ्गावयवः असर्वनामस्थानयजादिपरः यः अन्, तस्य अकारस्य लोपः भवति इत्युच्यते। एवं खलु? यदा स्वादिपरः यः अन्, तस्य अकारस्य लोपः भवति। वा न वा? तर्हि तथा अर्थे कृते, एवञ्च अर्थे कृते कश्चन भेदः अस्ति। पश्यन्तु, भस्य अङ्गस्य अनः अकारस्य लोपः। कथयति? मनसा मनसा अनसा मनसा इत्यत्र अतिव्याप्तिः, नाम अत्र अतिप्रसङ्गः स्यात्। नाम अत्र नापेक्षितः, नकारोत्तरवर्ती यः अकारः वर्तते तस्य लोपः नापेक्षितः, परन्तु अत्रापि प्राप्नुयात्। एवं खलु? तर्हि मनसा अनसा, नाम अनस् इति शब्दः अथवा मनस् इति शब्दः वर्तते। एकत्र चिन्तयामः। मनस् इत्यस्मात् टाप् प्रत्ययः खलु भवति, तस्य आ इति अवशिष्यते। मनस् आ। एवं खलु? किमुक्तं? भस्य अङ्गस्य अनः अकारस्य। भसंज्ञा कस्य वर्तते? सर्वादौ अङ्गं किं वर्तते? मनस् अथवा अनस्। तस्य भसंज्ञा अस्ति, यतः परतः टाप् अजादिप्रत्ययः वर्तते, तस्य आ अवशिष्यते। एवं खलु? तस्य अनः अकारस्य, तत्र अन् वर्तते खलु? एवं खलु? अङ्गस्य अन्ते नास्ति, अङ्गीकुर्मः, मध्ये तु अस्ति। म एतदनन्तरम् अन् वर्तते, तदनन्तरम् अस् वर्तते। तर्हि अन् इत्यस्य अकारस्य लोपानन्तरं मकारात् परतः अकारस्य एव श्रवणं न स्यात्, मनसा इति स्यात्। अपि च अन् इत्यत्र अनसा, अनस् इत्यत्र अन् इत्यत्र अकारस्य लोपः स्यात्, नसा इत्येव स्यात्। नसा मनसा इति अनिष्टरूपद्वयं लभ्येत। रूपं तु किमपेक्षितम्? अनसा मनसा, न तु नसा मनसा। खलु? अत्र अतिव्याप्तिः स्यात्। परन्तु यथा मूले व्याख्यानं कृतं, किं पश्यन्तु, अङ्गावयवः असर्वनामस्थान यजादिस्वादिपरः यः अन्, तस्य अकारस्य लोपः भवति। नाम अङ्गावयवः सः भवेत्। परन्तु एवम् उक्ते सत्यपि अनसा मनसा इत्यत्र अङ्गावयवत्वम् अस्ति एव खलु? वा न वा? अनसा मनसा नाम यथा सूत्रार्थः कृतः वर्तते, तथा यदि नाम मूले कौमुदीकारेण यथा सूत्रार्थः कृतः वर्तते, तदा अपि अनसा मनसा इत्यत्र अन्नित्यस्य अङ्गावयवत्वम् अस्ति एव खलु? अङ्गावयवः असर्वनामस्थान यजादिस्वरः, यजादिस्वादिपरः यः अन्। एवं खलु? तर्हि
यजादिस्वादिपरः यः अन्, आम् आम्, यजादिस्वादि नाम साक्षात् तस्मात् अन् इत्यस्मात् परतः सः अजादिः प्रत्ययः अपेक्षितः। भेदः अस्ति, भेदः अस्ति। यूषन् इत्यत्र तु अङ्गावयवः अन् इति सत्यम्, अपि च तस्मात् साक्षात् परतः कः वर्तते? अजादिप्रत्ययः शस् वर्तते। प्रकृते तु अनस्मनस् इत्यत्र भस्य अङ्गस्य अवयवभूतः अस्ति अन्, अङ्गीकुर्मः। अनसा इत्यत्र अन्, मनसा इत्यत्र च अन्, म एतदनन्तरं विद्यमानः अन्, परन्तु सः अन् असर्वनामस्थाने यजादिस्वादिपरः नास्ति। इदानीं विषयः स्पष्टः। अनसा इत्यत्र अन् एतस्मात् परतः कः वर्तते? टाप् प्रत्ययः अस्ति वा? न खलु, अस् इति अस्ति। मनसा इत्यत्र मनसि इत्यत्र मनस् आ इत्यत्र अन् एतस्मात् परतः कः वर्तते? अजादिप्रत्ययः टा इति अस्ति वा? न खलु, अस् इति अस्ति। एवं खलु। अतः एवमपि सूत्रार्थः दुष्टः एव। कथं? एतत्र उक्तं भस्य अङ्गस्य अनः अकारस्य लोपः इत्येवं रीत्या सूत्रार्थकथनमपि न युज्यते इति। अग्रे कथयति, अनः इत्यावर्त्य अन्नन्तस्य भस्य अङ्गस्य अनः अकारस्य लोपः इति व्याख्याने तु, नाम अनः इति नाम अल्लोपोनः इति अनः इति वर्तते खलु, तस्य आवर्तनं कुर्मः इति कथयति। नाम द्वित्वं कुर्मः। यथा अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इत्यत्र प्रत्ययः इत्यस्य आवर्तनं कुर्मः खलु, आवर्तनेन तत्र अभीष्टार्थं पश्यामः खलु। तर्हि प्रकृतेपि अनः इत्यस्य आवर्तनं कृत्वा एवं वदामः। कथम्? अन्नन्तस्य भस्य अङ्गस्य अकारस्य, नाम तादृशमेव अङ्गम् अपेक्षितं यस्य अन्ते अन् भवतु, मध्ये न। यथा अनस् मनस् इत्यत्र मध्ये अन् वर्तते। कथयति, अन्नन्तस्य भस्य अङ्गस्य अकारस्य लोपः इति व्याख्याने तु अनः तक्षण इत्यत्र अतिव्याप्तिरेव। अनस्तक्षण, अनस्तक्षण नैव क्षन्तव्यम्। अनः इत्यस्य अन्वयः पृष्ठे अस्ति, तक्षण इति भिन्नमस्ति इति चिन्तयामि। पुनः पश्यन्तु, अनः इत्यावर्त्य अन्नन्तस्य भस्य अङ्गस्य अनः अकारस्य लोपः इति व्याख्याने तु अनः तक्षण इत्यत्र अतिव्याप्तिरेव। अत्र तक्षण इत्यत्रैव अतिव्याप्तिः दर्श्यते इति चिन्तयामि अहम्। अथवा अनः इत्यत्र अनः इति पृथक्तया उपयुज्यमानं वर्तते वा इति द्रष्टव्यम्। तथा चेत् अनस् इति शब्दः खलु स्यात्। एवं सत्यं, शकटार्थे अयं शब्दः प्रयुज्यते। अनः क्लीबलिङ्गे नाम नपुंसकलिङ्गे भवति। अनः, अनसि, अनांसि, एवं रीत्या। अन्धातोः असुन् इति प्रत्ययः भवति। तत्र तदेव अनस् इति शब्दः निर्मितः भवति। अन्नम् इत्यपि अर्थः भवति। जननी, जन्म, जन्मी इति अन्येपि पर्यायशब्दाः कोशेषु दृश्यन्ते। आं, तर्हि अनस् इति शब्दः एव पृथक् पदमेव, नाम पृथक् पदद्वयम् अत्र विवक्षितं वर्तते इति चिन्तनीयं। क्व एकम् अनः, अपरञ्च तक्षण, तृतीया विभक्तेः एकवचनं तक्षन्। कथयति इत्यत्र अतिव्याप्तिरेव। कथम् अतिव्याप्तिः? पश्यन्तु, पुनः पश्यन्तु किमुक्तवान्। अनः इति आवर्त्य, नाम अनः इत्यस्य एकवारं पुनः पाठम् अत्र कुर्मः। अनः अनः इति कुर्मः। तर्हि अर्थं कथम्? अन्नन्तस्य भस्य अङ्गस्य यः अकारः
एवं खलु अन्नन्तस्य भस्य अङ्गस्य अनः अकारः एवं खलु अन्नन्तं यदङ्गं तत्रापि कीदृशं भसौन्यकं तस्य अनः अकारः तस्य अन् इत्यस्य यः अकारः तस्य लोपः इति व्याख्याने तु अनस् तक्षण इत्यत्र अतिव्याप्तिरेव कथम् अतिव्याप्तिः तक्षण आमाम् अतिव्याप्तिः कथं यतोहि तक्षन् इति अन्नन्तम् अङ्गं वर्तते अनस् इत्यत्र तु अन्नन्तम् अङ्गं नास्ति खलु वा न वा तक्षण नाम सूत्रार्थः कथं क्रियमाणः अस्ति अस्माभिः तु तदनुगुणम् अनस् अपि च तक्षण इत्यत्र खलु प्रवर्तनीयं तत्र कथम् अतिव्याप्तिः इति च द्रष्टव्यं किमुक्तम् अन्नन्तस्य भस्य अङ्गस्य एवं खलु तक्षन् इत्यत्र अन्नन्तम् अङ्गं वर्तते इदं सम्यक् तक्षन् इत्यत्र भङ्गस्य भस्य अङ्गस्य अनः अकारस्य नाम अन् इत्यस्य यः अकारः तस्य लोपः तर्हि तक्षन् इत्यत्र तु अन्नन्तम् अङ्गं वर्तते तस्य भसौन्या वर्तते अपि च तस्य अनः अकारोऽपि वर्तते तस्य लोपः तृतीयाविभक्तेः एकवचने अपेक्षितः खलु अतः तक्षणा इत्यत्र तृतीयाविभक्तेः एकवचने अतिव्याप्तिः इत्यत्र अतिव्याप्तिरेव इति कथयन् अस्ति तक्षणा इत्यत्र अतिव्याप्तिः इति तु चिन्तनीयम् आम् यदि अनः अत्र पृथक्तया वयं पदं स्वीकुर्वन्तः स्मः अनस् तत्र तु अन्नन्तमङ्गमेव नास्ति तत्र तु असन्तम् अङ्गं वर्तते अस् अन्ते वर्तते यदि पृथक्तया इदं स्वीक्रियते आम् अनस्तक्षणा इति एकमेव पदं भवति वा तथा तु न स्यात् कोशः द्रष्टव्यः यदि प्रसिद्धं पदमिदं स्यात् तर्हि निश्चयेन तत्र कोशे निर्देशः कृतः स्यात् नैव तथा न सद्यः दृश्यते कोशद्वये दृष्टम् अतः एषा पङ्क्तिः चिन्तनीया गतपङ्क्तिद्वये तु गतसूत्रार्थद्वयं यदाक्षिप्तं तत्र आक्षेपः तु युज्यते इति अहं चिन्तयामि प्रकृतपङ्क्तौ आक्षेपः न युज्यमानः वर्तते वा इति भाति अनः इत्यस्य आवर्तनं कुर्मः तदनन्तरम् अन्नन्तस्य भस्य अङ्गस्य अनः अकारस्य लोपः इति यदि कथयामः तर्हि अनस् नाम अनः इति पदं यदि स्वीकुर्मः स्वतन्त्रं तस्य तु अन्नन्तमेव नास्ति तत्र तु अतिव्याप्तेः प्रश्नः एव नास्ति तत्तु त्यज्यताम् तक्षन् इत्यत्रापि तक्षन् टा इत्यवस्थायाम् अन्नन्तमङ्गं वर्तते किं तक्षन् भसंज्ञकं वर्तते सत्यं तस्य अनः अकारस्य लोपः अपेक्षितः एव खलु अतः तक्षणा इति रूपं भवत्येव खलु अतः तत्र अतिव्याप्तिः तृतीयाविभक्तेः एकवचने सापि अत्र स्पष्टतां न प्राप्नुवती वर्तते अतिव्याप्तिरेव अतः भवन्तः सुधीयश्रोतारः अत्र पङ्क्तेः समन्वयनप्रकारं यदि कञ्चन पश्यन्तः सन्ति तर्हि कृपया मामपि बोधयन्तु सूचयित्वा इति अहं प्रार्थये अस्तु तर्हि सद्यः कदाचित् भवितुमर्हति मम अत्र विलम्बेन अवगमनं भवेत् कदाचित् अग्रे किमपि कञ्चन पौर्वापर्यान्तरं दृष्ट्वा तदा मनसि आगच्छति यदि कालान्तरे अपि कथयेयं स्मृत्वा सद्यः तु पङ्क्तेः समन्वयनम् अहं न पश्यन्नस्मि अत्र इति कृत्वा मया अग्रे गम्यते अस्तु किमुच्यते तस्माद् उक्तैव व्याख्या
इति अन्यत्र विस्तरः। नाम एतेन कारणेन या उक्ता व्याख्या अस्ति, नाम या उक्ता सा एव व्याख्या इति भावः। का या मूले यः सूत्रार्थः उक्तः, किम् अङ्गावयवः असर्वनामस्थान यजाज्वादिपरः यः तस्य अकारस्य लोपः स्यात्। एवं खलु। एषा एव व्याख्या युज्यते। एवं रीत्या अत्र प्रकारद्वयेन, तृतीयप्रकारे मम संशयः, प्रकारद्वयेन पूर्वं यः सूत्रार्थः उक्तः तत्र दोषाः वर्तन्ते, अपेक्षितानि रूपाणि न च लभ्यन्ते इति तत्र अस्माभिः ज्ञातव्यं। समीचीनम्। यद्यपि एते विचाराः मूलेनोक्ताः तथापि व्याख्यात्रा उक्ताः इति कृत्वा अस्माभिः यथामति तत्र समन्वयनं कृतं भवतु। अग्रे गच्छामः। कथयति यूषन् अस् इत्यत्र षकारात् अकारस्य लोपे यूष् न अस् इति स्थिते, मया पूर्वम् उक्तमासीत् यत् नकारस्य णत्वं भविष्यति, यूष्णस् सस्य ऋत्वे विसर्गे सति यूष्णः इति रूपं भवति खलु। तत्र नाम यूष् न अस् इत्यस्याम् अवस्थायां तत्र णत्वार्थं, नाम नकारस्य णत्वं भवतु, तदर्थम् अत्र सूत्रम् अधुना वर्तते, आरब्धव्यम् अथवा आरब्धं वर्तते। सूत्रं भवति एवम्। अस्माकं पूर्वश्रुतं सूत्रम् अट्कुप्वाङ्नं व्यवायेति इत्यत्र अस्य सूत्रस्य समग्रस्य तत्र अनुवर्तनं भवति इति वयं जानीमः। अतः इदं सूत्रं पूर्वं श्रुतं वर्तते, परन्तु कौमुद्याः क्रमे तु तावत् अधुना इदं सूत्रम् अस्माभिः वर्तते पठ्यमानं। किं तत्र उच्यते? सूत्रं वर्तते रषाभ्यां नोणः समानपदे इति। एवं खलु। तत्र विग्रहः द्रष्टव्यः। आदौ पदपरिचयः रषाभ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं वर्तते। तत्र व्याख्याता कथयति रषाभ्याम् इति दिग्योगे पञ्चमी। केन सा पञ्चमी? अन्यारादितरर्थे दिक्छब्दाञ्चूत्रपदाजाहि कारकेषु पठिष्यते अग्रे तत्सूत्रम्, अथवा एषा दिग्योगपञ्चमी। समीचीनं। तत्र कथयति परस्य इत्यध्याहार्यम्, अर्थात् तस्मादित्युत्तरस्य इति परिभाषा आगत्य उपतिष्ठते। अग्रे समानशब्दः एकपर्यायः। अस्तु अस्तु अस्तु, तत् पश्यामः। ततः पूर्वम् अन्येषामपि पदानां परिचयं प्राप्नुमः। अग्रिमं पदं वर्तते नो, अर्थात् नः। सन्धिवशात् तत्र उत्वादिकं कृत्वा गुणादिकं च विधाय नो इति श्रूयते। वस्तुतः नः इति वर्तते। तत् षष्ठ्यन्तं पदं वर्तते। षष्ठीविभक्तेः एकवचनान्तं वर्तते। मूलशब्दः भवति न। एवं खलु। नकारान्तः शब्दः भवति, व्यपदेशीवद्भावेन नकारान्तत्वम् इति वदामः। न इति तस्य षष्ठ्यन्तं नः इति। यथा जगत् इत्यस्य षष्ठी एकवचने जगतः इति भवति, तद्वत् अत्र न इत्यस्य षष्ठीविभक्तेः एकवचने नः इति भवति। एवं खलु। ततः णः अयं तु तत्र इदं तु प्रथमान्तं पदं वर्तते विधीयमानम्। अत्र अकारः उच्चारणार्थकः अस्ति इति स्मरन्तु। उच्चारणसौकर्यार्थः गृहीतो वर्तते। नाम अकारसहितः एषः णकारः नास्ति, सङ्घातः नास्ति। अत्र स्वरव्यञ्जनयोः सङ्घातः नाम समूहः नास्ति। अत्र ण इति पृथगेव वर्तते। नाम पृथक् नाम एकः व्यञ्जनम् एव अत्र विवक्षितम् ण इति भावः। अस्तु। आम्, विग्रहः द्रष्टव्यः रषाभ्याम् इत्यस्य। सम्यक्। तत्र रश्च षश्च, अत्रापि अकारः उभयत्र उच्चारणार्थकः वर्तते। रश्च षश्च, वस्तुतः रेफः एव अथवा रकारः एव अत्र व्यञ्जनभूतः विवक्षितः।
व्यञ्जनरूप एव रेफः अत्र अपेक्षितः। अत्रापि सङ्घातो नास्ति। ष षश्च अत्रापि षकाररूपं व्यञ्जनमेव विवक्षितम्, अत्रापि सङ्घातो नास्ति। ताभ्यां रसाभ्यां इति उक्तम्। एवं खलु। समानपदे, समानं चैतत् पदं च समानपदम् इति उच्यते। तस्मिन् समानपदे इति उच्यते। सम्यक्। अग्रे कथयति। व्याख्यातारं पश्यन्तु। समानशब्दस्य कः अर्थः इति कथयति। अन्येषां तु अर्थः ज्ञातः। वर्षाभ्याम् इति पञ्चमी अस्ति, पञ्चम्याः अर्थं जानीमः। नः इति षष्ठी वर्तते, षष्ठ्याः अर्थं जानीमः, षष्ठीस्थाने योगः। णः इति प्रथमान्तं वर्तते, प्रथमान्तं विधीयमानं भवति इति च वयं जानीमः। समानपदे इति पदं किं भवति तद्वयं जानीमः, परन्तु समानशब्देन अत्र किं ग्राह्यम् इति अस्ति विशेषः। तद् व्याख्याता अत्रैव स्पष्टीकुर्वन् वर्तते। समानशब्दः एकपर्यायः। एक इत्यस्मिन् अर्थे समानशब्दः अत्र प्रयुज्यमानः वर्तते। यथा तत्र उदाहरणमपि अस्ति किं, यथा समानग्रामा वयम् इति। नाम वयं सर्वेपि समानग्रामाः स्मः। नाम अस्माकं ग्रामः तत्र समानः वर्तते, अर्थात् एकः एव वर्तते, भिन्नः नास्ति। अथवा भिन्नाः ग्रामाः अस्माकं न वर्तन्ते। अस्माकम् एकः एव ग्रामः वर्तते। अतः वयं समानग्रामाः वर्तामहे। समीचीनम्। अस्य एव नामान्तरम् अखण्डम् इत्यपि अत्र चिन्तनीयं। समानपदम् अर्थात् एकमेव पदम् अथवा अखण्डं पदम्। अखण्डं पदम् अर्थात् असमस्तं पदम्। यत्र बहूनि पदानि न स्युः, एकमेव पदं स्यात् तावदेव। बहूनि पदानि क्व भवन्ति? समासे अपि भवन्ति, वाक्ये अपि भवन्ति, परन्तु वाक्ये तु पृथक् पृथक्तया पदं भवति। एकं पदम्, अपरम् एकं पदम्, अपरम् एकं पदम्, एवं भवति। परन्तु अत्र समानपदम् इत्यनेन असमस्तपदं विवक्षितं, न तु समस्तपदं। समीचीनम्। अथवा एकमेव, असमस्तपदं च एकमेव पदं भवति सर्वदा। सम्यक्। यद्यपि समस्तपदाय अपि एकत्वेन व्यवहारः क्रियते, परन्तु तस्य निर्माणं बहुभिः अवान्तरपदैः जायमानं भवति अथवा जातं भवति। अत्र तु असमस्तं पदम् एकं विशुद्धं शुद्धं केवलम् एकमेव पदम् अपेक्षितं वर्तते इति आदौ एव अत्र स्पष्टता कर्तव्या। यद्यपि एषा स्पष्टता तत्र अस्माभिः अट्कुपाङ्गं व्यवायेपि इति सूत्रपठनसमये अपि कृता। तथापि तत्र यत् तस्य अर्थः येन सूत्रेण विना न सम्भवति, रसाभ्यां नोणः समानपदे, तत् सूत्रम् अधुना अस्माभिः पठ्यमानं वर्तते अपेक्षानुरोधेन। सम्यक्। आम्, तर्हि अग्रे कथयति व्याख्याता। यथा अग्रे आधारसप्तमी बलात् विद्यमानाभ्याम् इति लभ्यते। एवं खलु। नाम आधारसप्तमी वर्तते क्व? समानपदे। तद्बलात् समानपदे विद्यमानाभ्याम् इति। नाम समानपदे विद्येते तौ रसौ। नाम रेफः वा षकारः वा, तस्मिन् पदे रेफः वा, तस्मिन् पदे षकारो वा। कदाचित् एकस्मिन् पदे उभयोरपि संयुतिः भवितुम् अर्हति, परन्तु तत्पद उदाहरणे प्रायशः रेफः वा षकारः वा भवेत्। विद्यमानाभ्यां नाम समानपदे विद्यमानात् रेफात् अथवा विद्यमानात् षकारात्, एवं रीत्या तत्र सङ्गतिः कर्तव्या। सम्यक्। इति लभ्यते। नाम आधारसप्तमी वर्तते समानपदे इत्यत्र
परसप्तमी नास्ति, नाम निमित्तसप्तमी नास्ति, तस्मिन् इति निर्दिष्टे पूर्वस्य इति नास्ति, आधारसप्तमी एषा वर्तते, एवं खलु इति कृत्वा विद्यमानाभ्यां नाम समानपदे विद्यमानाभ्यां रेफषकाराभ्याम् अथवा रसाभ्याम् इति अर्थः अत्र लभ्यते। सम्यक् अग्रे गच्छति। नः इति षष्ठी तदुक्तमेव। तदाह एकपदस्थाभ्यां सूत्रार्थम् अधुना पश्यामः, एवं खलु। तत्रापि कथयन्नस्ति, किं पश्यन्तु। आम्, एकत्वञ्च इह अखण्डत्वं विवक्षितं, तद् अग्रे पठिष्यामः। आदौ सूत्रार्थं दृष्ट्वा आगच्छामः, किं कथयति। एकपदाभ्यां रेफषकाराभ्यां परस्य, नाम एकस्मिन् एव पदे यदि रेफः वर्तते तस्मात् परस्य, अथवा यदि षकारः वर्तते तस्मात् च परस्य, एवं खलु। अत्र एवं न चिन्तयन्तु यत् एकस्मिन्नेव पदे रेफोऽपि विवेक्षितः षकारोऽपि विवेक्षितः, न, तथा न। एकस्मिन् तत्र क्रमशः अस्माभिः सङ्गतिः कर्तव्या। आम्, संयोगवशात् कदाचित् एकस्मिन्नेव पदे रेफोऽपि भवितुम् अर्हेत्, षकारोऽपि भवितुम् अर्हेत्, सः भिन्नः विषयः। परन्तु एकस्मिन् कस्मिंश्चित् पदे यदि रेफः वर्तते, षकारो वा वर्तते, तर्हि तस्मात् रेफात्, तस्मात् षकारात् च परस्य इति भावः। लाघवदृष्ट्या पञ्चमी द्विवचनेन एव उक्तम्, एकपदाभ्यां रेफषकाराभ्याम् इति। कथयति परस्य णस्य णः स्यात्, नाम नकारस्य णत्वं भवति इति कथयति। सम्यक्। समानः सरलः विषयः। वयं तत्र अस्माकं सविधे उदाहरणं तादृशं लब्धं वर्तते, यूष्णः इत्यत्र। पश्यन्तु स्थितिमुपरि, यूष्ण अस्, एवं खलु। अस्तु, अग्रे गच्छामः। तत्र यूष्णस् इति एकमेव पदं वर्तते इति स्मरन्तु, पदद्वयं नास्ति। अस्तु, व्याख्याता तत्र काश्चन स्पष्टताः कुर्वन् अस्ति, तदपि पश्यामः। एकत्वञ्च इह अखण्डत्वं विवक्षितम् इति कथयति। वा न वा? अखण्डत्वं नाम खण्डखण्डत्वं न, खण्डत्वं नाम बहवः खण्डाः नापेक्षिताः तत्र, एवं खलु। नाम बहूनि पदानि नापेक्षितानि, बहूनां पदानां समाहारः नापेक्षितः, एकमेव पदम् अपेक्षितम्, अर्थात् समासः नापेक्षितः, समस्तपदं न असमस्तपदमेव अपेक्षितम् इति भावः। सम्यक्। कथयति एकत्वञ्च इह अखण्डत्वं विवक्षितं पदे इत्येतावता एव सिद्धे। नाम तत्रापि कारणं कथयति, नाम कथम् अखण्डत्वम् अत्र उच्यते, नाम पदे इत्येतावता एव सिद्धे समानग्रहणसामर्थ्यात्। नाम कथमेवम् उच्यते, अखण्डत्वमपेक्षितं। तर्हि तत्र उच्यते यदि पदं, नाम सर्वविधमपि यदि पदम् अत्र अपेक्षितम् अभविष्यत्, समस्तं पदं वा असमस्तं पदं वा एकं पदं वा अनेकं पदं वा इत्येवं यदि सर्वविधमपि यदि यत्र पदम् अपेक्षितम् अभविष्यत्, तर्हि रसाभ्यां नोणः पदे इत्येव कथयति स्म। समानपदे इति न कथयति स्म। तत्र समान इत्यस्य ग्रहणं न स्म करोति सूत्रकारः। अतः समानग्रहणसामर्थ्यात् अत्र अयम् अर्थः लभ्यते, नाम अखण्डत्वम् इत्येव अत्र अपेक्षितम् इति। सम्यक्। अन्यथा किं स्यात्, नाम यदि एवं न उच्येत, तत्र समानपदे इत्यत्र समान इत्यस्य ग्रहणं यदि न क्रियेत, तर्हि किं स्यात्, कापत्तिः स्यात् इति अग्रे वक्ष्यते। रामनाम इत्यादौ तत्र आपत्तिः, अनिष्टापत्तिः स्यात् इति वक्ष्यते। तच्च वयम् अग्रिमे पाठे पठिष्यामः। अद्य तावत् एतावन्तमेव भागं पठित्वा अत्रैव वयम् उपसंहरामः। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च
अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः 50 पाठः अथवा 50तमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः।